पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् श्री गुरुभ्यो नमः। श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। श्लोक नंबर 46। यावानार्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्य समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम्। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु। श्रीगुरुभ्यो नमः। धन्यवाद महोदय। नमस्ते। महान् सन्तोषः। सर्वेषां नमस्कारः। अद्य वयं कर्मणि प्रयोगविषये पठामः। 18 पाठः। 18 पाठं वयं पठामः। यावत् पर्यन्तं वयं कर्तरि प्रयोगं पठितवन्तः। अत्र संस्कृते प्रयोगत्रयमस्ति। कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति त्रयमस्ति। आङ्ग्लभाषायां वाय्स् इति वदन्ति किल, एक्टिव् वाय्स्, पैसिव् वाय्स् इति तत्र द्वयमस्ति। अत्र संस्कृते तस्य 1-to-1 मैपिङ्ग् कर्तुं न शक्नुमः। लूस्लि वाय्स् इति वक्तुं शक्नुमः, किन्तु साक्षात् वाय्स् इति वदामः चेत् अत्र क्लेशाय भवति। कारणं वदामि, आङ्ग्लभाषायां पैसिव् वाय्स् अस्ति। अत्र संस्कृते किमपि पैसिव् नास्ति, सर्वम् एक्टिव् एव। एकैकः अपि एक्टिव् एव अत्र। किन्तु सर्वम् एक्टिव् इत्युक्ते किमर्थं प्रयोगत्रयम् इति प्रश्नः भवति एव। अतः अत्र संस्कृते कस्य प्राधान्यं तदनुसृत्य अत्र प्रयोगः भवति। कर्तुः प्राधान्यं वा अथवा कर्मणः प्राधान्यं वा अथवा भावस्य प्राधान्यं वा, कुत्र प्राधान्यं वर्तते तदनुसृत्य अत्र प्रयोगः भवति।
कर्तृ कर्तुः प्राधान्यं कर्तृप्राधान्यम् इति वदामः समस्तपदं कर्तृप्राधान्यं भवति चेत् अत्र कर्तरी प्रयोगः अथवा कर्तृवाच्यम् इति वदामः अनन्तरम् इदानीं कर्ता तस्य प्राधान्यं नास्ति कर्मणः प्राधान्यम् अस्ति यस्य कस्यापि प्राधान्यं भवितुमर्हति किल सर्वदा कर्तुः प्राधान्यमेव किमर्थं कर्म अपि प्राधान्यं प्राप्नोति यत्र कर्मणः प्राधान्यं भवति तत्र कर्मणि प्रयोगः भवति अतः कर्मवाच्यम् इति वदामः अनन्तरं यत्र कर्म एव भवितुं न अर्हति अकर्मकः धातुः तत्र भावप्राधान्यं भवति अतः भावस्य प्राधान्यं भवति तद् भावे प्रयोगः सर्वं सप्तमी एकवचने शैली कर्तरी प्रयोगः कर्मणि प्रयोगः भावे प्रयोगः इति प्रयोगत्रयं भवति एकविषयः इदानीं कथं वयं जानीमः एकवाक्यं कर्तरी प्रयोगे अस्ति वा अथवा कर्मणि प्रयोगे अस्ति वा अथवा भावे प्रयोगे अस्ति वा इति वयं कथं जानीमः अस्तु अत्र विषयाः सन्ति द्वयोः अथवा त्रयोः क्रियापदं समानं तुल्यं भवति वा न भवति क्रियापदे अपि भेदः भवति कर्तरी वाक्ये पट् धातोः लट् लटि लट् एव लटि इति वदामः लटि प्रथमपुरुषे एकवचने पठति भवति तदेव कर्मणि पठ्यते भवति पठति पठ्यते वयं पठ्यते श्रुत्वा वयम् अवगन्तुं शक्नुमः यदि कर्तृवाच्यं नास्ति पठ्यते हस्यते गम्यते यथा ते पूर्वं यकारः श्रूयते तत्र कर्मवाक्यं भवितुम् अर्हति सामान्यतया कर्मवाक्यं भवति अत्र कर्तरि मध्येपि दशमगणे चोरयति तत्र यकारः अस्ति इति कारणात् तत्र कर्म इति न तत् कर्तृक्रियापदमेव अतः सामान्यतया इदानीं अहं स्वरूपं वदामि कर्तरी प्रयोगे क्रियापदम् अत्र परस्मैपतिरूपमपि स्वीकरोति आत्मनेपतिरूपमपि स्वीकरोति धातुः आत्मनेपति धातुः भवति आत्मनेपतिरूपं स्वीकरोति धातुः परस्मैपति धातुः अस्ति चेत् परस्मैपतिरूपं स्वीकरोति धातुः उभयपदी भवति चेत् रूपद्वयमपि स्वीकरोति रूपद्वयं स्वीकरोति बालकः पठति बालिका वन्दते कुत्र कुत्र अनुसरति वचने अनुसरति पुरुषे अनुसरति स्पष्टम् एतद् अस्माकं परिचयः अस्ति यावत्पर्यन्तं वयं पठितवन्तः इदानीं कर्मवाच्यं पश्यामः कर्मणि प्रयोगे कर्मणि प्रयोगः इत्युक्ते कर्मप्राधान्यम् अतः कर्मप्राधान्यम् इति कारणात् यत्र प्राधान्यम् अस्ति तद् अहं पूर्वम् उक्तवान् प्रथमाविभक्तिं स्वीकरोति अतः कर्मणि प्रयोगे कर्मपदं प्रथमाविभक्तिं स्वीकरोति क्रियापदं कर्म अनुसृत्य रूपं स्वीकरोति वचन परिवर्तनम् अथवा पुरुष परिवर्तनं सर्वं कर्म अनुसृत्य भवति अत्र कर्तारम् अनुसृत्य न भवति कारणं कर्मणि प्रयोगः कर्म प्राधान्यम् अस्ति कर्मपदं प्रथमा विभक्ति मध्ये भवति क्रियापदं कर्म अनुसृत्य वचनरूपं स्वीकरोति अनन्तरं पुरुषरूपं स्वीकरोति पुनः कर्तृवाक्ये विद्यमान क्रियापदं तस्य एव कर्मणि परिवर्तनं भवति चेत् अत्र किञ्चित् टिङ्करिङ्ग् भवति समानक्रियापदं न भवति अत्र ते अन्तः भवति कर्मणि प्रयोगे अनन्तरं ते पूर्वं यकारः श्रूयते यदा ते इति वदामि तत् सर्वं लटि प्रथमपुरुषे एकवचने अस्तु इदानीं कर्ता किं भवति कर्ता तृतीया विभक्तिं स्वीकरोति
कर्मणि प्रयोगे कर्ता तृतीया विभक्तिं स्वीकरोति, कर्म प्रथमा विभक्तिं स्वीकरोति, क्रियापदं कर्मपदम् अनुसृत्य रूपं स्वीकरोति। उदाहरणार्थं बालकः ग्रन्थः ग्रन्थं पठति, ग्रन्थः अस्ति, बालकः ग्रन्थं पठति, तत्र प्रयोगे इदानीं तस्य एव परिवर्तनं कुर्मः कर्मणि प्रयोगे। इदानीं बालकः कर्ता, तत् तृतीया विभक्तिं स्वीकरोति, बालकेन, तत्र ग्रन्थं द्वितीया विभक्ति मध्ये अस्ति, तद् कर्मपदम्। अत्र कर्मणि प्रयोगे कर्म प्राधान्यम् अस्ति इति कारणात् प्रथमा विभक्तिं स्वीकरोति, अतः बालकेन ग्रन्थः पठ्यते। ग्रन्थः प्रथमा विभक्ति मध्ये अस्ति, तद् एकवचने अस्ति, अनन्तरं प्रथमपुरुषे अस्ति, अतः पठ्यते रूपं। स्पष्टम्? इदानीं बालकाः ग्रन्थं पठन्ति, बहु सुलभं, वयं बहुवारम् अभ्यासं कृतवन्तः। बालकः ग्रन्थं पठति, बालकाः ग्रन्थं पठन्ति, बालकाः ग्रन्थं पठन्ति, तत्र अधिकविश्लेषणं न आवश्यकं, बहु परिचितवाक्यम्। इदानीं कर्मणि प्रयोगे तस्य अनुवर्तनं कुर्मः चेत् बालकाः प्रथमा विभक्ति मध्ये अस्ति, इदानीं तद् तृतीया विभक्ति मध्ये भवति। बालकाः किं भवति? बालकैः, तृतीया विभक्ति। बालकाः बहुवचनम्, अतः अत्रापि बहुवचनं, तृतीया विभक्ति, बालकैः। अनन्तरम् अत्र ग्रन्थ एकवचने अस्ति, अतः अत्र ग्रन्थः, बालकैः ग्रन्थः पठ्यते। केन कारणेन पठ्यते? पूर्ववाक्यं बहुवचनवाक्यं, बालकाः ग्रन्थं पठन्ति, एक बहुवचनवाक्यं, तस्य एव इदानीं कर्मणि प्रयोगे परिवर्तनं कुर्मः चेत् बालकैः ग्रन्थः पठ्यते, एकवचनवाक्यं। कारणं किम्? अत्र कर्म प्राधान्यं, कर्मपदं ग्रन्थः तद् एकवचने अस्ति, अतः क्रियापदमपि एकवचने एव भवति। किन्तु कर्तृवाक्ये अत्र कर्तृप्राधान्यम् इति कारणात् तत्र कर्ता बहुवचने अस्ति इति कारणात् क्रियापदं बहुवचनं स्वीकरोति। अत्र तु कर्तृप्राधान्यं नास्ति, अतः कर्ता किमपि भवतु, तृतीया विभक्ति मध्ये अस्ति, अतः क्रियापदं तृतीया विभक्ति मध्ये किं पदम् अस्ति इति न पश्यति, चतुर्थी विभक्ति मध्ये किं पदम् अस्ति, सप्तमी विभक्ति मध्ये किं पदम् अस्ति इति दृष्ट्वा तस्य रूपपरिवर्तनं न भवति। क्रियापदं सर्वदा प्रथमा विभक्ति मध्ये किं पदम् अस्ति इति दृष्ट्वा तद् अनुसृत्य रूपं स्वीकरोति। अत्र कर्मपदं प्रथमा विभक्ति मध्ये अस्ति इति कारणात् कर्मणि प्रयोगे क्रियापदमपि कर्म अनुसृत्य तद् एकवचने भवति चेत् एकवचनरूपं स्वीकरोति, तद् बहुवचने भवति चेत् बहुवचनरूपं स्वीकरोति, द्विवचनं भवति द्विवचनरूपं स्वीकरोति, तद् प्रथमपुरुषे भवति चेत् प्रथमपुरुषरूपं स्वीकरोति, अनन्तरं मध्यमपुरुषः भवति चेत् मध्यमपुरुषरूपं स्वीकरोति, उत्तमपुरुषः भवति चेत् उत्तमपुरुषरूपं स्वीकरोति। अत्रापि नवरूपाणि भवन्ति, कारणं प्रथमपुरुषस्य अपि एकवचनं द्विवचनं बहुवचनम् इति रूपत्रयं भवति कर्मणि मध्ये अपि। अनन्तरं तादृशमेव मध्यपुरुषे अपि एकवचन द्विवचन बहुवचन इति रूपत्रयम्, उत्तमपुरुषे अपि एकवचन द्विवचन बहुवचन इति रूपत्रयं, नवरूपाणि। यथा कर्तरी वाक्ये नवरूपाणि भवन्ति क्रियापदानां, तादृशमेव कर्मणि वाक्ये अपि कर्मणि प्रयोगे अपि क्रियापदानां नवरूपाणि भवन्ति। अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु। सन्देहः नास्ति। अतः वयम् इदानीम् अग्रे गच्छामः। यदा कर्मणि वाक्यं रचयामः किम् आवश्यकं? प्रथमं क्रियापदानां ज्ञानम् आवश्यकं। किमपि धातुः भवति, पट्, लिक्, गम्, श्लाघ्, वन्द्, स्मृ, स्मरति, सर्वं क्रियापदानि सन्ति एव। इदानीं कर्मणि प्रयोगे इदानीम् अस्मिन् वर्गे लट् एव वयं पठामः। कर्मणि लट् एव अद्यतनवर्गस्य एतदेव प्रधानकार्यम्। अथवा पुस्तके 18 पाठे कर्मणि लट् एव।
अतः लट् इति वर्तमानकालविषये एव पठामः। वर्तमानकाले बहु क्रियापदानि सन्ति, धातवः सन्ति, क्रियापदानि सन्ति। अतः तेषां रूपाणि कथं भवन्ति? तत्रापि नवरूपाणि भवन्ति एकैक धातोः। अतः तस्मिन् विषये किञ्चित् अभ्यासं कृत्वा वयम् अग्रे पुस्तकं पठामः चेत् बहु लाभाय भवति, साहाय्यं भवति। इदानीं पश्यतु, पट् धातु, अत्र कर्तरी प्रयोगे वयं जानीमः पठति, पठसि, पठामि। तदपि पठति, पठतः, पठन्ति, पठसि, पठतः, पठत, पठामि, पठावः, पठामः। अत्र नवरूपाणि अहं न लिखितवान्, तस्य आवश्यकता नास्ति, केन कारणेन वयं पठितवन्तः। इदानीं कर्मणि प्रयोगे अहं एकवचन, द्विवचन, बहुवचन, पुनः प्रथमपुरुष, उत्तमपुरुष, मध्यमपुरुष, नवरूपाणि अत्र दर्शितानि। एकवारं वयं पारायणरीत्या अहं पठामि। यदा शब्दरटनं भवति तदा अस्माकं एतद् सुलभं भवति। क्रियापदानां परिचयं विना वयं वाक्यं रचयितुं न शक्नुमः। अस्तु, पट् धातोः कर्मणि प्रयोगे पठ्यते, पठ्येते, पठ्यन्ते, पठ्यसे, पठ्येथे, पठ्यद्वे, पठ्ये, पठ्यावहे, पठ्यामहे। इदानीं पश्यतु, अत्र कर्तरी मध्ये पठति, पठसि, पठामि अस्ति। अत्र धातु तु समानमेव, पट् धातु एव। इदानीम् अत्र आत्मनेपदी रूपं स्वीकरोति, यकारः श्रूयते, पठ्यते, पठ्येते, पठ्यन्ते, पठ्यसे, पठ्येते, पठ्यद्वे, पठ्ये, पठ्यावहे, पठ्यामहे। खादति, खादति, खादसि, खादामि इति कर्तरी प्रयोगे भवति। खाद्यते, खाद्येते, खाद्यन्ते, खाद्यसे, खाद्येते, खाद्यत्वे, खाद्ये, खाद्यावहे, खाद्यामहे। पिब, पिबति, पिबसि, पिबामि कर्तरी प्रयोगे। अत्र पीयते प्रथम पुरुषे, पीयते, पीयेते, पीयन्ते, पीयसे, पीयेते, पीयद्वे, पीये, पीयावहे, पीयामहे। पच, पचति, पचसि, पचामि कर्तरी। अत्र कर्मणि पच्यते, पच्येते, पच्यन्ते, पच्यसे, पच्येते, पच्यद्वे, पच्ये, पच्यावहे, पच्यामहे। अत्र पश्यतु, सर्वं मन्त्रधातु इव भवति। कारणम् आत्मनेपदी धातु आत्मनेपदी रूपं स्वीकरोति इति कारणात् सर्वम् आत्मनेपदीवत् अत्र रूपाणि भवन्ति। पठामि, पठामः इति तादृशरूपं न भवति। अत्र पच्यामहे, आत्मनेपदीवत् वन्दामहे तादृशरूपं भवति। अस्तु, अनन्तरम् अन्य एकं दृष्ट्वा अग्रे गच्छामः। इदानीं पुनः पुनः वयं रटनं कुर्मः चेत् बहु सुलभं भवति, किमपि कष्टं नास्ति। सूचयति, सूचयसि, सूचयामि। अत्रापि यकारः श्रूयते, दशमगणे अस्ति इति कारणात् अत्र दशमगणे भवति चेत् यकारः श्रूयते एव। अनन्तरम् अत्र पश्यतु, कथयति, कथयसि, कथयामि, चोरयति, चोरयसि, चोरयामि। दशमगणे विद्यमानधातूनां यकारः श्रूयते एव। किन्तु अत्र पश्यतु, सूच्यते, सूच्येते, सूच्यन्ते, सूच्यसे, सूच्येते, सूच्यद्वे, सूच्ये, सूच्यावहे, सूच्यामहे। रूपं दृष्ट्वा वयं वक्तुं शक्नुमः अत्र कर्मणि प्रयोगे क्रियापदरूपम् इति। कत् धातु, कथयति, कथयसि, कथयामि, कथ्यते, कथ्येते, कथ्यन्ते, कथ्यसे, कथ्येते, कथ्यद्वे, कथ्ये, कथ्यावहे, कथ्यामहे। स्पष्टम्? इदानीं वयं पुस्तकं स्वीकुर्मः। पुटसङ्ख्या 19,100, 119।
119 118 अपि पठामः केवलम् अत्र पाठः अस्ति एक सम्भाषणं तद् अनन्तरं पश्यामः आरम्भे किञ्चित् रूपज्ञानं भवतु अनन्तरं वाक्यं कथं भवति इति वयं ज्ञानं प्राप्नुमः तदनन्तरम् अत्र पाठपठनं भवतु इदानीं अष्टादशोत्तर 118 एतानि वाक्यानि सावधानतया उच्चैः पठत छात्रेण श्लोकः पठ्यते इदानीं पश्यतु क्रियापदं पठ्यते कर्तृपदं छात्रेण तृतीयाविभक्ति मध्ये अस्ति कर्मपदं श्लोकः प्रथमाविभक्ति मध्ये अस्ति छात्रेण श्लोकः पठ्यते बालेन चाकलेः खाद्यते इदानीं कर्मपदं एकवचने अस्ति इति कारणात् क्रियापदमपि एकवचने अस्ति कर्तृपदम् अनुसृत्य न कर्मपदम् अनुसृत्य अत्र क्रियापदस्य रूपं भवति कर्मणि प्रयोगे मया फलरसः पीयते तेन भिक्षा त्यज्यते भिक्षां त्यक्तवान् त्यज्यते अस्माभिः देवः अर्च्यते इदानीं पश्यतु अस्माभिः कर्तृपदं बहुवचने अस्ति अस्माभिः तथापि क्रियापदम् अर्च्यते एकवचने अस्ति कारणं किं देवः कर्मपदम् एकवचने अस्ति इति कारणात् क्रियापदमपि एकवचने अस्ति एतत् वाक्यं एकवचनवाक्यं बहुवचनवाक्यं न तद् अस्माभिः सम्यक् स्मर्तव्यं नेत्रा देशः रक्ष्यते नेत्रा नेता तस्य तृतीया विभक्ति एकवचनं नेत्रा तृतीया विभक्ति एव स्वीकरोति किल कर्तृपदम् अतः नेत्रा नेत्रा देशः रक्ष्यते युष्माभिः सत्कार्यं क्रियते भवद्भिः चोरः ताड्यते कविना गीतं रच्यते भवत्या कार्यक्रमः अवलोक्यते अध्यापकेन ग्रन्थः लिख्यते सुधा सुधया स्त्रीलिङ्गपदं सुधया फलानि इष्यन्ते अत्र पश्यतु सुधा एकवचने कर्ता तु इदानीम् एकवचने अस्ति सुधा सुधया किन्तु फलानि सुधा फलानि इच्छति इदानीं तस्य परिवर्तनं भवति चेत् सुधया फलानि इष्यन्ते बहुवचनं कारणं फलानि बहुवचने अस्ति मित्रेण लेखन्यः नीयन्ते लेखन्यः बहुवचनं नीयन्ते दुर्जनैः सज्जनाः निन्द्यन्ते बहुवचनं त्वया कथाः उच्यन्ते पच् अत्र सम्प्रसारणं स्वीकरोति अतः ऊ भवति अतः एव उवाच भवति किल अतः उच्यते भक्ति उच्यते भवति रजकैः आचार्य सम्प्रसारणम् इत्युक्ते वकारस्य स्थाने यदा एण् स्थाने तस्य स्वराक्षरं भवति चेत् तत्र सम्प्रसारणम् इति वदामः एतत् सर्वं टेक्निकल् नाम एण् अक्षरं या रा ला वा तेषां स्थाने युक्त स्वरः भवति चेत् तद् सम्प्रसारणं यकारस्य सम्प्रसारणम् इ या इ समान्ताळु वकारस्य सम्प्रसारणम् उ ओष्ठौ अनन्तरं रेपस्य सम्प्रसारणं ऋकारः द्वयमपि मूर्धा अनन्तरं लकारस्य सम्प्रसारणं लृ अतः अत्र पश्यतु धातु किं बच् वकारः अस्ति इदानीम् अत्र किम् अभवत् उच्यते अभवत् वकारस्य स्थाने इदानीम् उकारः आगतः कारणं किम् अत्र सम्प्रसारणम् इति पाणिनिना उक्तवान् अतः अत्र वकारस्य स्थाने तस्य सम्प्रसारणम् उकारः अत्र आगतः आदेशः स्पष्टं स्पष्टम् आचार्य रजकैः वस्त्राणि क्षाल्यन्ते वस्त्राणि
अत्र अस्माकम् आरम्भस्तरे स्खलनं भवति एव कारणं अत्र कर्तृपदविषये एव अस्माकं गभीरज्ञानं दृढज्ञानम् अस्ति कर्तृवाक्येषु किन्तु कर्मणि वाक्यम् इदानीमेव वयं पठामः अत्र तस्य प्रभावकारणात् अत्र वचनभेदः भवति सर्वं भवति एव किन्तु सावधानतया अत्र किञ्चित् मस्तके स्थापयामः पुनः पुनः वाक्यानि उक्त्वा अथवा लिखित्वा अभ्यासं कुर्मः चेत् अनन्तरं कष्टं न भवति रजकैः वस्त्राणि क्षाल्यन्ते अत्र बहुवचनं किन्तु रजकैः इति कारणात् न वस्त्राणि इति कारणात् रजकैः वस्त्रं क्षाल्यते एव भवति रजकैः वस्त्राणि क्षाल्यन्ते भवता पत्रिकाः स्थाप्यन्ते बालेन विषयाः ज्ञायन्ते सर्वैः नियमाः पाल्यन्ते भवतीभिः स्पर्धाः आयोज्यन्ते सर्वं पठितवान् कारणं पुनः पुनः वयं शृणुमः चेत् एव कर्मणि वाक्यविषये परिचयः भवति इति कारणात् पूर्वम् अस्माभिः पठितानि वाक्यानि एतादृशानि बालः पाठं पठति अहं कार्यं करोमि त्वं मन्त्रान् स्मरसि छात्रः विषयं जानाति वयं देवं नमामः यूयं विद्यालयं गच्छत बहु परिचित वाक्यानि एव एतानि वाक्यानि परिशीलयत कर्तरि प्रयोगः कर्मणि प्रयोगः इदानीम् एकैकवाक्यस्य परिवर्तनं कृतमस्ति बालः पाषाणं क्षिपति पाषाणम् इत्युक्ते एकशिलाखण्डं क्षिपति बालेन पाषाणः क्षिप्यते अत्यन्तं सुलभविषयः कर्तृपदं तृतीयाविभक्तिं स्वीकरोति कर्मपदं प्रथमाविभक्तिं स्वीकरोति क्रियापदं कर्म अनुसृत्य रूपं स्वीकरोति क्रियापदे किञ्चित् टिङ्करिङ्ग् भवति अन्ते ते भवति पूर्वं यकारः भवति स्पष्टं सेवकः धनम् इच्छति सेवकेन धनम् इष्यते इष्येव धातु अतः इष्यते इष्यते सा शाटिकां क्षालयति तया शाटिका क्षाल्यते अहं लेखनीं नयामि मया लेखनी नीयते बालिका प्रश्नं लिखन्ति बालिकाभिः प्रश्नः लिख्यते भवान् घटीः पश्यति भवता घट्यः दृश्यन्ते इदानीं पश्यतु पश्यति अत्र भवति अत्र दृश्यते अथवा दृश्यन्ते इति भवति कारणं किं धातुः दृश्येव पश्यति धातुः नास्ति दृश्येव धातुः तस्य आदेशः पश्यति अभवत् कुत्रचित् तदपि अत्र व्याकरणविषयः अस्ति सर्वलकारेषु दृश्य पश्य भवति वा इत्युक्ते न वयं जानीमः अत्र यदा लिट् भवति भविष्यत्काले भेदः भवति एव धातु अनुसृत्य एव रूपं भवति अत्र आदेशः न भवति उदाहरणार्थं गम् धातोः आदेशः गच्छति अत्र लट्टि तदेव लिट् भविष्यत्काले किं भवति गमिष्यति गम् धातु एव तत्र रूपम् अत्र आदेशः नास्ति अनन्तरं गच्छतु अत्र आदेशः अस्ति गच्छेत् तत्र आदेशः अस्ति गम् स्थाने गच्छति किन्तु अत्र लिट् मध्ये धातु एव भवति तस्य आदेशः नास्ति अत्रापि कर्मणि प्रयोगे धातु एव आधारः धातोः आचार्य आचार्य परिवर्तनं वा आदेशः इत्युक्ते न न अत्र तस्य स्थाने एतद् आगच्छति इति अर्थे गम् धातु स्थाने गच्छति रूपं भवति तत्र कुत्र भवति लटि भवति अस्तु आचार्य किन्तु ऋत् मध्ये भवति वा न भवति
कारणं किं कारणम् अस्ति तत्सर्वम् इदानीम् एतद् संस्कृतम् इत्युक्ते बहु स्ट्रक्चर्ड् कुत्र कुत्र ईदृश परिवर्तनं भवति कुत्र कुत्र न भवति सर्वम् अत्र पाणिनिना उक्तम् अस्ति तद् अत्र आवश्यकता नास्ति इति कारणात् तत्र वयं प्रवेशं कुर्मः तादृशं भवति इदानीं पा एव पिब् भवति अनन्तरं दृश्य एव पश् भवति एतत् सर्वम् आदेशः इति वदामः अस्तु अस्तु आचार्य पुनः एकः सन्देहः परस्मैपदी भवतु आत्मनेपदी भवतु क्रियापदम् आत्मनेपदी रूपमेव स्वीकरोति आम् आम् सत्यं भवती इदानीं सम्यक् अवगतवती धन्यवादः परस्मैपदी भवतु आत्मनेपदी भवतु अत्र कर्मणि प्रयोगे सर्वम् आत्मनेपदी रूपमेव स्वीकुर्वन्ति कारणं वयं किं कृतवन्तः साक्षात् औपदेशिक धातुं स्वीकृतवन्तः वा न किल धातुपाठे पट् अस्ति किन्तु वयं पठ्य इति स्वीकृत एक टिङ्करिङ्ग् कृतवन्तः किल अतः अत्र परिवर्तनं भवति पठ्यते भवति आमाचार्य अस्तु अनन्तरं त्वया आसन्दाः मार्ज्यन्ते अस्माभिः आपणः गम्यते पश्यतु गच्छति अत्र गम्यते अवधेयम् कर्तरी प्रयोग संबंध वाक्यानां परिशीलनानन्तरं वयं कर्तरी प्रयोगस्य नियमान् एवं संग्रहीतुं शक्नुमः अहम् उपस्थापन समये उक्तवान् इदानीम् एकवारं वयं पठामः तदा दृढीकरणं भवति एव कर्तरी प्रयोगे कर्तृपदं प्रथमाविभक्त्यन्तं भवति यथा छात्रः श्लोकं पठति इत्यत्र छात्रः इति कर्तृपदं प्रथमाविभक्त्यन्तम् अस्ति अथवा प्रथमाविभक्ति मध्ये तिष्ठति कर्तरी प्रयोगे कर्मपदं यदि भवति तर्हि द्वितीयविभक्त्यन्तं भवति यथा लेखकः ग्रन्थं लिखति इत्यत्र ग्रन्थम् इति द्वितीया विभक्त्यन्तम् अस्ति अतः अत्र कर्तरी प्रयोगे कर्मपदं द्वितीया विभक्तिं स्वीकरोति कर्तरी प्रयोगे सर्वदा सर्वत्र कर्मपदं भवितव्यम् इति न इदानीम् अत्र एव पश्यामः लेखकः लिखति इति लिखामः चेदपि वाक्यं शुद्धम् अत्र कर्मपदं नास्ति लेखकः इति क्रियापदम् अस्ति लेखकः इति कर्तृपदम् अस्ति लिखति इति क्रियापदम् अस्ति अतः लेखकः लिखति शुद्धं वाक्यं कर्तरी वाक्यं किन्तु अत्र कर्मपदम् अनुक्तम् अस्ति अतः कर्मपदम् उक्तं चेत् द्वितीया विभक्तिं स्वीकरोति अनुक्तं चेत् तत्र न भवति एव अस्तु कर्तरी प्रयोगे कर्तुः क्रियापदस्य च वचनसम्बन्धः पुरुषसम्बन्धः च भवति अहम् उक्तवान् वचनसम्बन्धः अनन्तरं पुरुषसम्बन्धः पुरुषसम्बन्धः इत्युक्ते उत्तमपुरुषः मध्यमपुरुषः प्रथमपुरुषः अनन्तरम् अत्र वचनम् इत्युक्ते एकवचनं द्विवचनं बहुवचनं कर्तृपदम् एकवचनं चेत् क्रियापदमपि एकवचनान्तं भवति कर्तृपदं द्विवचनान्तं बहुवचनान्तं वा चेत् क्रियापदमपि द्विवचनान्तं बहुवचनान्तं वा भवति कर्तारम् अनुसृत्य प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य वा क्रियापदस्य प्रयोगः भवति यथा छात्रः श्लोकं पठति अत्र वचनसम्बन्धः छात्रौ श्लोकं पठतः द्विवचनं छात्राः श्लोकं पठन्ति बहुवचनं प्रथमम् एकवचनवाक्यम् अनन्तरं द्विवचनवाक्यम् अनन्तरं बहुवचनवाक्यम् इदानीं सः कार्यं करोति त्वं कार्यं करोषि अहं कार्यं करोमि अत्र प्रथमवाक्यं अत्र प्रथमपुरुषे अस्ति अनन्तरं द्वितीयवाक्यं मध्यमपुरुषे अस्ति अनन्तरं तृतीयवाक्यम् उत्तमपुरुषे अस्ति अतः एव सः त्वम् अहम् अतः सः अतः करोति भवति त्वं करोषि भवति अहं करोमि भवति अतः क्रियापदम् अपि तत्रापि परिवर्तनं भवति
अतः पुरुषसम्बन्धः। एते अंशाः अस्माभिः पूर्वमपि परिशीलिताः स्युः एव। एवमेव कर्मणि प्रयोगसम्बन्धवाक्यानि परिशील्य वयं कर्मणि प्रयोगस्य नियमान् एवं सङ्ग्रहीतुं शक्नुमः। कर्मणि प्रयोगे कर्तृपदं तृतीयाविभक्त्यन्तं भवति। कर्मणि प्रयोगे कर्मपदं प्रथमाविभक्त्यन्तं भवति। कर्मणि प्रयोगे कर्मणः क्रियापदस्य च वचनसम्बन्धः पुरुषसम्बन्धः च भवति। कर्मपदम् एकवचनान्तं चेत् क्रियापदमपि एकवचनान्तं भवति। कर्मपदं द्विवचनान्तं बहुवचनान्तं वा चेत् क्रियापदमपि द्विवचनान्तं बहुवचनान्तं वा भवति। कर्म अनुसृत्य प्रथमपुरुषस्य मध्यमपुरुषस्य उत्तमपुरुषस्य वा क्रियापदस्य प्रयोगः भवति। सर्वम् अहं पूर्वम् उक्तवान्। यथा बालकेन चाकलेहः खाद्यते। बालकेन चाकलेहौ खाद्येते द्विवचनं। बालकेन चाकलेहाः खाद्यन्ते बहुवचनं। बालकेन सः ताड्यते प्रथमपुरुषः। बालकेन त्वं ताड्यसे। बालकेन अहं ताड्ये। लघुबालकः भवति चेत् पितामहं ताडयति कदाचित्। बालकेन अहं ताड्ये। पितरं न ताडयति। पितामहम् अथवा मातामहं ताडयति, मातामहीं ताडयति। अस्तु, अवधेयं कर्तृप्रयोगः बालकः पठति, वचनसम्बन्धः पुरुषसम्बन्धः। अनन्तरं श्लोकं द्वितीयाविभक्ति मध्ये अस्ति। अनन्तरं कर्मणि प्रयोगे कर्तृपदं तृतीयाविभक्ति बालकेन। अनन्तरं कर्मपदम् इदानीं प्रथमाविभक्ति श्लोकः। अनन्तरं क्रियापदम् अत्र किञ्चित् भेदः अस्ति, पठ्यते इति। अनन्तरम् अत्र कर्मणि वाक्ये कर्मपदम् अनन्तरं क्रियापदं द्वयोः मध्ये सम्बन्धः अस्ति। ये सर्वं यत् वयम् उक्तवन्तः तत्सर्वम् अत्र एकचित्ररूपेण दर्शितमस्ति। कर्मणि प्रयोगे वाक्यानि एवं भवन्ति। बालेन सह दृश्यते, बालेन तौ दृश्येते, बालेन ते दृश्यन्ते, बालेन त्वं दृश्यसे, बालेन युवां दृश्येते, बालेन यूयं दृश्यत्वे, बालेन अहं दृश्ये, बालेन आवां दृश्यावहे, बालेन वयं दृश्यामहे। अवधेयम्। इदानीम् एतत् पुस्तकं बहु उत्तमम् अस्ति। कर्तरि कर्मणि अनन्तरं भावप्रयोगविषये बहु उत्तमतया अत्र लिखितवन्तः। बहु सम्यक् अस्ति। अनन्तरं कर्तरि प्रयोग कर्मणि प्रयोग परस्मैपदी पठति धातु पट् कर्मणि प्रयोगे यकारः मध्ये आगच्छति पठ्यते बहु सुलभम्। अनन्तरम् आत्मनेपदी सेव् धातु सेव् याते सेव्यते। उपरि दत्तेषु धातुरूपेषु परस्मैपदीनाम् अन्ते ति इति आत्मनेपदीनाम् अन्ते ते इति च अस्ति। कर्मणि प्रयोगे तु उभयविधानाम् अपि धातूनाम् अन्ते ते इति आत्मनेपदी रूपमेव भवति। कर्मणि प्रयोगे धातोः अनन्तरं य इति श्रूयते। इदानीं वयम् अभ्यासं कुर्मः चेत् सम्यक् भवति। अतः क्रियापदैः सह मूलधातवः अपि निर्दिष्टाः सन्ति धातवः इति कारणात् तेषां यथा निर्देशं कर्मणि रूपं लिखत। इदानीं कर्तरीतः कर्मणि परिवर्तनं करोतु। पठति पठ्यते। जपति कोऽपि वदति वा? जप्यते पश्यति दृश्यते दृश्यते। उत्तमं। जानाति ज्ञायते ज्ञायते। यावत् पर्यन्तं जानाति तस्य धातु ज्ञा इति वयं न जानीमः चेत् कष्टं भवति। यदा ज्ञा इति जानीमः चेत् ज्ञा अर्थं या योजयतु मध्ये अनन्तरं ते ज्ञायते। इच्छति इष्यते। इष्येव धातु
अतः यदा कर्मणि प्रयोगे वयं प्रविशामः तदा धातूनां विषये किञ्चित् ज्ञानम् आवश्यकम्। जिग्रति घ्रायते ग्रा एव धातु, अतः ग्रायते। बहु पृष्ठभागे शब्दः श्रूयते। अनन्तरं वन्दते वन्द्यते वन्द्यते वन्द् धातु यकार योजयतु वन्द्यते। वीक्षते वीक्ष्यते ईक्ष वी अन्त ईक्ष्य वी एक उपसर्गः। ईक्ष वीक्ष वीक्ष्यते। लभते लभ्यते लब् धातु अतः लभ्यते। अधस्तन कर्तृ प्रयोगवाक्यानि कर्मणि प्रयोगवाक्यत्वेन परिवर्त्य लिखत। कर्तृ प्रयोग कर्मणि इदानीं परिवर्तनम्। अर्जुनः प्रश्नं पृच्छति, अर्जुनेन प्रश्नः पृच्छ्यते। इदानीं वैश्वानरः अन्नं पचति। वैश्वानरेण अन्नं पच्यते। बहु उत्तमम्। एषः विषयं जानाति। एतेन विषयः ज्ञायते। ज्ञायते। उत्तमम्। अभिमन्युः सन्देशं प्रेषयति। अभिमन्युना सन्देशः प्रेष्यते। बहु उत्तमम्। अहं कथां शृणोमि। मया कथां श्रूयते। पुनः वदतु। मया कथा श्रूयते। मया कथा एव प्रथमावृत्ति। मया कथा श्रूयते। श्रूयते श्रूयते एव। मया कथा श्रूयते, मया कथाः श्रूयन्ते। अस्तु। सः कथं मन्यते। तेन हतः मन्यते। तेन हतः मन्यते। क्षत्रियः युद्धं लभते। क्षत्रियेण क्षत्रियैः क्षत्रियेण युद्धं लभ्यते। उत्तमं। क्षत्रियेण युद्धं लभ्यते। केन कारणेन क्षत्रिये एकवचनमेव। अतः पुनः बहु बैक्ग्रौण्ड्। अस्तु। शिष्ये गुरुं सेवते। शिष्येन गुरुः सेव्यते। उत्तमं। केशवः विभूतियोगं कथयति। केशवेन विभूतियोगः कथ्यते। बहु उत्तमं। जनाः इन्द्रजालं वीक्षन्ते। आचार्य महोदय अत्र षोडश प्रश्नं कृष्णः भक्तान् इच्छति। भवती वदतु। कृष्णेन आचार्य कृष्णेन भक्ताः इष्यन्ते। अस्तु महोदय। इष्यते इष्यन्ते भक्ताः अस्ति इति कारणेन इष्यन्ते इति भवति। आम् आम्। कर्मपदं वचने भवति चेत् क्रियापदं बहुवचने भवति। कर्मपदम् एकवचने चेत् क्रियापदम् एकवचने भवति। कर्मपदं द्विवचने भवति चेत् क्रियापदं द्विवचने भवति। कुत्र? कर्मणि प्रयोगे। इदानीं कमला भगिनी पृच्छतु। आचार्य 18 वाक्यं पुनः वदतु। धूमः वह्निम् आवृणोति। धूमः जानीमः किल पुगै। अस्तु अस्तु। धूमेन वह्निः आव्रियते। आव्रियते वृ धातु आव्रियते। उपसर्गः। अस्तु अग्रे गच्छामः। धन्यवादः। अस्तु भगिनि। अग्रे गच्छामः वा? धातुः व्यञ्जनान्त चेत् यकार योजनेन कर्मणि रूपं सिद्ध्यति। बहु अत्यन्तं सुलभविषयः एव। काद् खाद्यते, पट् पट्यते, किद् किद्यते। यकार योजयतु, अनन्तरं तकार योजयतु, बहु सुलभं भवति। यथा रक्षति रक्ष्यते, रक्ष धातु यकार योजयतु, अनन्ते रक्ष्यते। खादति खाद्यते,
येषां धातूनां कर्तरी प्रयोगे यकारः दृश्यते तेषां धातूनां कर्मणि प्रयोगे एकः एव यकारः दृश्यते पुनः पुनः अत्रापि यकारः अस्ति पुनः मया अत्र यकारः योजने यकार न एक यकारः एव भवति उदाहरणार्थं तद् सर्वं कुत्र भवति इत्युक्ते दशमगणे भवति अन्य एकगणे अपि भवति दशमगणे निश्चयेन भवति शालयति शाल्यते यकारः अस्ति अनन्तरम् एक एकारः एव शाल्यते सूचयति सूच्यते कारणं किं धातुः शाल् एव शाल् प्लस् या प्लस् ते शाल्यते अत्र वाक्यं कथं क्रियापदं किम् इति किमर्थं पश्यति चेत् भ्रमणं भवितुम् अर्हति धातुः शाल् व्यञ्जनान्त धातु अनन्तरं यकारः साक्षात् वयं योजयामः शाल्यते सूच्यते अस्तु इदानीम् अधस्तनवाक्यानि सावधानतया पठत कर्तरी प्रयोगः कर्मणि प्रयोगः सः दुर्गुणं त्यजति तेन दुर्गुणः त्यज्यते कार्यकर्ता गीतं गायति कार्यकर्ता तृतीया विभक्ति कार्यकर्ता गीतं गीयते अहम् आम्ररसं पिबामि मया आम्ररसः पीयते सौचिकः वस्त्रं माति सौचिकेन वस्त्रं मीयते मा इत्युक्ते मापणं मापणं करोति किल अनन्तरं कर्तनं करोति अतः मा मा इति धातु माति अत्र पश्यतु का आकारान्त पा आकारान्त मा आकारान्त अत्र आकारान्त धातु भवति तदा ईकारः श्रूयते पश्यतु गीयते पीयते मीयते कर्मणि क्रियापदं निर्माणं कुर्मः तत्र एतत् अस्माभिः स्मर्तव्यम् अस्तु आकारान्तानां धातूनां कर्मणि प्रयोगे इ भवति यथा दा दीयते पा पीयते इति भवति अस्तु यतोदाहरणं यतो उचित धातुरूपेण रिक्तस्थानानि पूरयत सर्वे उपहारान् ददाति उपहारान् अपि सर्वे उपहारान् ददाति सर्वैः उपहाराः दीयन्ते नायकः नेतृत्वं विदधाति नायकेन नेतृत्वं विधीयते गायकेन गीतं गीयते गायकेन गीते गीयते द्विवचनं गायकेन गीतानि गीयन्ते इदानीं भवन्तः अत्र कुर्वन्तु कुम्भकारेण घटः कोऽपि वदति वा निर्मायते निर्मीयते मा ई भवति इति किल शृणोतु धातोः अन्त अक्षरम् आ भवति चेत् अत्र कर्मणि प्रयोगे ई इति श्रूयते मा मी भवति पा पी भवति वदतु निर्वेक उपसर्ग एव निर्मीयते कुम्भकारेण घटौ निर्मीयेते निर्मीयेते एतस्य पूर्णवाक्यं वक्तव्यं कुम्भकारेण घटौ निर्मीयेते कुम्भकारेण घटाः निर्मीयन्ते बहु उत्तमम् इदानीं तेन कार्यं विदा विधीयते तेन कार्यं विधीयते
अनन्तरं ओ तेन कार्यं तेन विधीयते कार्ये विधीयेते तेन कार्याणि विधीयन्ते सन्यासिना वस्तु हा हा धातु जहाति हा सन्यासिना सन्यासिना वस्तु हीयते सन्यासिना वस्तुनि हीयेते सन्यासिना वस्तूनि हीयन्ते बहु उत्तमं विशेष क्रियापदानि कर्तरि कर्मणि च प्रथमपुरुषस्य एकवचनरूपम् उच्चैः पठत धातुः अर्थं कर्तरि कर्मणि अहं पठामि भवन्तः केवलं शृण्वन्तु जि जयति जीयते चि चिनोति चीयते अदि अदीते अदीयते श्रु शृणोति श्रूयते स्तु स्तौति स्तूयते यै महोदय स्तु धातु स्तुति स्तौति द्वयोः सम्बन्धः अस्ति वा सु एव स्तौति सु धातुतः एव स्तुतिः भवति स्तुति अपि एतत् स्तुति तु नामपदं भवति सु धातु तस्य रूपं स्तौति अस्तु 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 धन्यवादः लटि रूपं स्तौति महोदय एक प्रश्नः अस्ति अभ्यास तृतीय अभ्यासः पञ्चमः प्रश्नः पुस्तकस्य मध्ये हायते इति अस्ति दत्तमस्ति महोदय हायते हायते हायन्ते न न न न जहाति अस्तु अनन्तरं तस्य रूपं हीयते एव हा अस्ति इति कारणात् हीयते एव पुस्तके अन्य किमपि दत्तं चेत् अशुद्धम् अस्तु धन्यवादः हीयते हीयते हीयन्ते स्पष्टं धन्यवादः स्पष्टं स्तु स्तौति स्तूयते यै ध्यायति ध्यायते ग्रा जिग्रति ग्रायते क्री क्रीणाति क्रियते नी नयति नीयते कृ करोति क्रियते दृ धरति ध्रियते वृ वृणोति व्रियते तृ तरति तीर्यते अत्र दीर्घमस्ति तृ तरति तीर्यते स्मा दमति मायते ग्मा ग्मा अनन्तरं यकार योजयतु मायते अवधेयम् इकारान्तानाम् उकारान्तानां च धातूनां कर्मणि प्रयोगे दीर्घं रूपं भवति यथा जी जीयते ह्रस्व इकारः भवति दीर्घः भवति स्तु स्तूयते ह्रस्व उकारः भवति दीर्घः भवति कर्मणि मध्ये ईकारान्तानाम् ऊकारान्तानां च धातूनां कर्मणि प्रयोगे दीर्घं रूपं भवति तदेव दीर्घं दीर्घमेव भवति इदानीं यथा नी नीयते तु दूयते ऋकारान्तस्य धातोः रि ऋकार दीर्घ दीर्घ ऋकारान्तस्य ईर् ऐकारान्तस्य आ इति च प्रायः भवति कुत्रचित् अपवादः भवितुमर्हति अतः एव प्रायः यथा कृ क्रि रि क्रियते अनन्तरं तृ तीर्यते यै ध्यायते ध्यायते पुंसां ध्यायते पुनः पुनः वयं पठामः चेत् रूपं स्वयं स्फुरति अत्र पुनः पुनः यद् भवति यद् भवति यद् आरम्भस्तरे अनन्तरं वयं रूपं सुलभतया वयं स्मरामः कारणम् अहं प्रेषितवान् टेबल् किमर्थं प्रेषितवान् सर्वम् उट्टङ्कनं कृत्वा भवन्तः पारायणवत् प्रतिदिनं पठन्तु तदा एव झटिति रूपम् अस्माकं मुखे पतति
अस्तु सर वन डाउट महोदय वन डाउट पेज नंबर 123 लास्ट एंट्री मा मदि मायते इज इट नॉट गोइंग टू बी मीयते एक निमिषं द्मा दमति दमति द्वीयते वरकूडादा माना ई वर्णो ईकार वर्णो இல்ல तद् कुत्रचित् ईदृशं भवति सर्वं तत्र न करोतु एक टेम्प्लेट् इति सर्वं तत्र एव न तिष्ठति भाषा किल अत्र यद् दत्तमस्ति मायते मा मायते ओके अनन्तरं पा पीयते अत्र मा किमर्थमित्युक्ते नास्ति अत्र किमपि एक सूत्रं भवितुम् अर्हति अवधेयम् ओवर् इदानीं किञ्चित् अभ्यासं कुर्मः चेत् तिष्ठति एव रक्षकः शत्रून् जयति तद् कर्तरि प्रयोगे अस्ति कर्मणि प्रयोगे परिवर्तनं करणीयं रक्षकेन शत्रवः जीयन्ते शिक्षिका ग्रन्थम् अधीते शिक्षिकया ग्रन्थम् अधीयते पुनः वदतु ग्रन्थः ग्रन्थः अधीयते पूर्णवाक्यं वदतु भगिनि शिक्षिकया ग्रन्थः अधीयते उत्तमं सा लेखनीं क्रीणाति तया लेखनी क्रियते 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 पुनः शुद्धवाक्यं वदतु जी तया लेखनी क्रियते उत्तमं सेवकः स्यूतान् नयति सेवकेन स्यूताः नीयन्ते बहु उत्तमं बालिकाः वस्त्राणि धरन्ति बालिकया बहु शब्दः श्रूयते बालिकाभिः बालिकाभिः वस्त्राणि दीयन्ते ध्रियन्ते ध्रियन्ते पुनः वदतु बालिकाभिः वस्त्राणि ध्रियन्ते उत्तमं सैनिकः नदीं तरति सैनिकेन नदी तीर्यते बहु उत्तमं भाषणकारः विषयं प्रस्तौति भाषणकारेण विषयः प्रस्तूयते बहु उत्तमं यूयं सत्कार्यं कुरुत युष्माभिः सत्कार्यं क्रियते उत्तमं यतिः भगवन्तं स्तौति यतिना भगवान् स्तूयते बहु उत्तमं अवधेयं यदि धातोः आरम्भे वकारः दृश्यते तर्हि तस्य उ इति परिवर्तनं भवति तदेव सम्प्रसारणम् इति अहम् उक्तवान् वद् वदति उद्यते वकारस्य स्थाने उकारः वच् वक्ति उच्यते वप् वपति उप्यते वह् वहति उह्यते आह्वे आह्वयति आहूयते दीर्घः भवति आहूयते अस्तु इदानीं यथोचितेन कर्मणि प्रयोगेन रिक्तस्थानानि पूरयत शिक्षकेन सह अत्र बद् धातु अस्ति वच् अनन्तरम् आह्वे अत्र पश्यामः चेत् सः तौ ते त्वं युवां यूयम् अहम् आवां वयम् इति नवरूपाणि बद् नवरूपाणि कर्मणि प्रयोगे लटि वच् नवरूपाणि आह्वे नवरूपाणि वदति वा अत्र प्रथमपुरुषे एकवचनम् अनन्तरं प्रथमपुरुषे द्विवचनं प्रथमपुरुषे बहुवचनं पुनः मध्यमपुरुषे एकवचनं द्विवचनं बहुवचनं उत्तमपुरुषे एकवचनं द्विवचनं बहुवचनम् इति रूपाणि शिक्षकेन बद् धातु शीघ्रं कोऽपि वदति वा उद्यते पूर्णवाक्यं वक्तव्यं शिक्षकेन सह उद्यते शिक्षकेन तौ उद्येते शिक्षकेन ते उद्यन्ते पर्याप्तम् अन्य कोऽपि त्रयं वदति वा अथवा कापि शिक्षकेन त्वं
शिक्षकेन त्वम् उद्येते उद्यसे न न अशुद्धं पुनः वदतु शिक्षकेन त्वम् उद्यसे शिक्षकेन त्वम् उच्यते शुद्धं वा उद्यसे उद्येव किल उद् या से ते स्थाने से भवति तावदेव उद्यसे शिक्षकेन त्वम् उद्यसे अनन्तरं शिक्षकेन युवाम् उद्येते उद्येते उद्यते अनन्तरं शिक्षकेन यूयम् उद्यद्वे उत्तमम् अन्य कोऽपि वदति वा शिक्षकेन आम् उद्ये अहम् उद्ये शिक्षकेन आवाम् उद्यावहे शिक्षकेन वयम् उद्यामहे उत्तमं बच् धातु अन्य कोऽपि तादृशमेव शीघ्रं शीघ्रं वदतु शिक्षकेन सः उच्यते शिक्षकेन तौ उच्येते शिक्षकेन ते उच्यन्ते उत्तमम् उच्यते उच्येते उच्यन्ते आम् आम् अन्य कोऽपि वदति वा शिक्षकेन त्वम् उच्यसे शिक्षकेन युवाम् उच्येते शिक्षकेन यूयम् उच्यद्वे उत्तमं बहु उत्तमम् अन्य कोऽपि शिक्षकेन अहम् उच्ये शिक्षकेन आवाम् उच्यावहे शिक्षकेन वयम् उच्यामहे बहु उत्तमम् आह्वे आह्वयति किल आह्वे आहूयते भवति शिक्षकेन सः आहूयते अहम् उक्तवान् अन्य कोऽपि वदति वा शिक्षकेन सः आहूयते शिक्षकेन तौ आहूयेते शिक्षकेन ते आहूयन्ते बहु उत्तमम् अन्य शिक्षकेन त्वम् आहूयसे शिक्षकेन युवाम् आहूयेते शिक्षकेन यूयम् आहूयद्वे अस्तु उत्तमम् शिक्षकेन अहम् आहूये शिक्षकेन आवाम् आहूयावहे शिक्षकेन वयम् आहूयामहे बहु उत्तमम् अत्र वयं स्थगनं कुर्मः अग्रिमवर्गे वयम् अग्रे पठित्वा अनन्तरं भावे प्रयोगविषये अपि वयं पठामः इदानीं किमपि अत्र सन्देहः अस्ति वा एतत् सर्वं एतत् किं मैथमेटिक्स् गणितमिव अस्ति कर्तरि प्रयोगः अस्ति अनन्तरं कर्मणि प्रयोगः कर्तरि प्रयोगे कर्ता प्रथमाविभक्तिमध्ये अस्ति अत्र कर्मणि प्रयोगे कर्ता तृतीयाविभक्तिमध्ये भवति अनन्तरं कर्तरि प्रयोगे कर्म द्वितीयाविभक्तिमध्ये अस्ति अत्र कर्मणि प्रयोगे कर्म प्रथमाविभक्तिमध्ये भवति अनन्तरं क्रियापदं कर्तरि प्रयोगे कर्तारम् अनुसरति अत्र कर्मणि प्रयोगे क्रियापदं कर्म अनुसरति अनन्तरं कर्तरि प्रयोगे ति अन्तः भवति ते अन्तः भवति द्वयमपि आत्मनेपदिरूपमपि भवति अनन्तरं परस्मैपदिरूपमपि भवति किन्तु कर्मणि प्रयोगे सर्वक्रियापदानि आत्मनेपदरूप अन्तः भवति अनन्तरम् अत्र कर्मणि प्रयोगे ते पूर्वं यकारः श्रूयते स्पष्टम् अनन्तरम् अहम् एतत् प्रेषितवान् ह्यः बहु क्रियापदानां नवरूपाणि लटि लटि इत्युक्ते लट् वाक्यानि उक्त्वा किञ्चित् अभ्यासं कुर्वन्तु अत्रापि बहु उत्तमपुस्तकम् अत्रापि अभ्यासः अस्ति अत्र अन्यपदं नामपदं परिवर्तनं करोतु तावदेव एकैक नामपदं परिवर्तनं कृत्वा तत्र अश्वः अस्ति चेत् गजः इति करोतु भवान् इति चेत् भवती इति करोतु किमपि किमपि परिवर्तनं कृत्वा अभ्यासं कुर्वन्तु यदा अभ्यासः भवति तदा एव सम्यक् वयं शीघ्रं वाक्यं वक्तुं शक्नुमः नो चेत् पुनः कर्तृवाक्यं लिखित्वा
अनन्तरम् एकैकं यदा लघु बालक करोति तदा अस्तु प्रथमाविभक्त्या तद् अहं तृतीयाविभक्ति करोमि, अनन्तरं द्वितीयाविभक्त्या प्रथमाविभक्ति करोमि, अनन्तरं योजयामि, सर्वं बहु मन्दं गच्छति। झटिति कदा भवति? पुनः पुनः वयम् अभ्यासं कुर्मः, अनन्तरं पुनः पुनः यदा नवरूपाणाम् एकपारायणवत् प्रतिदिनं पठामः चेत् तदनन्तरम् आवश्यकं न भवति। आरम्भस्तरे किञ्चित् अधिकप्रयासः करणीयः एव। भवती स्वीकरोतु। महोदय, आचार्य, एकः प्रश्नः। तत्र वहति ऊह्यते उक्तम् अस्ति किल? ऊ दीर्घं भवति चेत् अर्थं गेस् भवति। भगिनी, अत्र हिपोथेटिकल क्वेश्चन न पृच्छतु। वकारस्य स्थाने किम् उक्तमस्ति? अन्य किम् आवश्यकं भवति? दीर्घं भवति चेत् ऊह्यते, ऊ अक्षरं दीर्घं भवति चेत् ऊह्यते। ऊह्यते, तत्र कः विषयः? तत्र अर्थं भिन्न अस्ति किल? न ऊह्यते एव किल, ऊहति, ऊहते, ऊह्यते। ओ अस्तु, अत्र सम्प्रसारणस्य विषयः एव नास्ति किल। सम्प्रसारणं न उक्तवती अहं, मम सन्देहः निवारणेन पृच्छवती। ओ, भवती अत्र वक्ति किमर्थं वदति तत्र एव कष्टं जातं। कारणम् अत्र सम्प्रसारण वक्ति इत्युक्ते सम्प्रसारण अत्र एक अस्ति, कार्यमस्ति, किन्तु ऊहते अत्र सम्प्रसारण विषयः एव नास्ति। ऊह् धातु ऊह्यते। अस्तु अस्तु आचार्य, धन्यवादः। उत्तमम्। इदानीम् अन्य किमपि प्रश्नः, सन्देहः अस्ति वा? सन्देहः नास्ति चेत् हेममालिनी भगिनी स्वीकरोति। महोदय, वृणोति व्रियते इत्युक्ते किम्? वरन् शयनं करोति, अनन्तरं वरन् वरः एल्लं सोल्ற तमिळ् भाषायाम् अस्ति किल, तदेव। किमपि सन्देहः नास्ति चेत् इदानीं शान्तिमन्त्रं वदामः। शान्तिमन्त्रं वदति वा? एकवारम् अभवत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्री गुरुभ्यो नमः। हरिः ॐ।